देवस्य पत्न्यै नमः ओं सर्वस्य देवस्य पत्न्यै नमः ओं ईशानस्य देवस्य पत्न्यै नमः ओं पशुपतेर्देवस्य पत्न्यै नमः ओं रुद्रस्य देवस्य पत्न्यै नमः ओं उग्रस्य देवस्य पत्न्यै नमः ओं भीमस्य देवस्य पत्न्यै नमः ओं महतो देवस्य पत्न्यै नमः ओं जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते मधुकैटभविद्राविविधातृवरदे नमः रूपं देहि जलं देहि यशो देहि द्विषो देहि महिषासुरनिर्नाचविधातृवरदे नमः रूपं देहि जलं देहि यशो देहि द्विषो देहि या देवी सर्वभूतेषु विष्णुमायेति जब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं महादेवी तुभ्यं दास्यामि सुन्दरी नानाविधपरिमलपत्रपुष्पाक्षतकुङ्कुमपूजां समर्पयामि धूपं वनस्पत्युर्भवैर्दिव्यैर्नानागन्धैः युतः गृहे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां साक्षात् धूपमाघ्रापयामि जगज्योतिन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं वाडिकी नाकिस्तवि शुद्धाचमनीं समर्पयामि नैवेद्यं పెట్టు अवसरार्थं गोक्षीरान् निवेदयामि ओं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पाणिं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीं समर्पयामि ताम्बूलं पूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् इदं ताम्बूलं समर्पयामि शुद्ध आचमनीं समर्पयामि मङ्गलनीराजनम् కానీ ఓం సమ్రాట్ जय रमण गोविंद हरि ओम नमस्कार कंठे भद्राविजुभगे संजीव जगदां जतम् ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं इन्द्रश्चाग्निश्च राष्ट्रं ध्रुवं माङ्गल्यधारणमुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां फलानुकूल्य फलसिद्धिरस्तु। मांगल्यधारण मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्य फलसिद्धिरस्तु।